नमस्कार मित्राणि, शुभ संध्या। तो संप्रति वयं परिभाषा प्रकरण विषय चर्चा कुर्मः एव। अत्यंत महत्वपूर्ण भागं भवति, यतो हि एतस्मात् संदर्भात् प्रायः प्रश्न द्वयम् अथवा त्रयम् तु भवितुम् अर्हति। विगत वर्षस्य परीक्षायाम् अपि एतस्मात् संदर्भात् प्रश्न द्वयम् आसीत् एव। अतः तदनुगुणं अयं भागः अत्यंत महत्वपूर्णं भवति। अतः संप्रति वयं परिभाषा प्रकरण विषय जानीमः एव। केचन पारिभाषिकाः शब्दाः सन्ति, किमर्थं तस्य व्यवहारः तस्मिन् क्षेत्रे भवति इत्यादि विषये सामान्यरूपेण चर्चां कुर्मः एव। यदि एतावत्पर्यन्तं भवन्तः अत्र नूतनाः सन्ति तर्हि भवन्तः अत्र यूट्यूब सब्सक्राइब कर्तुम् अर्हन्ति। पुनश्च शिक्षकनियुक्तिसम्पर्कीयसूचना यदि भवन्तः प्राप्तुम् इच्छन्ति तर्हि भवन्तः अत्र इन्स्टाग्राम मध्ये माम् अनुकरणं कुर्वन्तु। अत्र अहं प्रतिदिनं संस्कृतशिक्षकनियुक्तिसम्पर्कीयसूचनां प्रेषयामि। पुनश्च PDF इत्यादिकं भवन्तः प्राप्तुम् इच्छन्ति चेत् टेलिग्राम मध्ये प्रविशन्तु, इतः PDF आदिकं भवन्तः प्राप्स्यन्ति एव। तर्हि आरम्भं कुर्मः। प्रारम्भिकसमये एकः शब्दः अस्ति परिभाषाप्रकरणस्य प्रारम्भिकशब्दः आगच्छति, किम् आगमः इति। किं नाम आगमः? स वदति तत्र, यदा कश्चित् वर्णः बहिष्टात् आगत्य कस्यचित् वर्णस्य समीपे मित्रवत् तिष्ठति तदा सः आगमः इति उच्यते। अर्थात् एकः वर्णः अस्ति, स वर्णः तत्र उदाहरणमात्र एकं दर्शयामि, पश्यन्तु। उदाहरणमात्र वदति बि छेदः इति पदद्वयम् अस्ति, किन्तु अत्र बि युक्तछेदमध्ये पश्यन्तु च इति वर्णस्य आगमः अभवत् एव। द्रष्टुमर्हन्ति एव इति चिन्तयामि। बिः पुनश्च छेदः इति पदद्वयम् अस्ति, एतयोः मध्ये अन्य एकः नूतनपदः किम् आगच्छति? च इति आगच्छति, तदेव किं भवति? आगमः इति भवति। एकवारं पुनश्च पश्यन्तु, कश्चित् वर्णः बहिष्टात्, अर्थात् अत्र बि युक्त छेदः, अत्र भवन्तः पश्यन्तु च वर्णः एव नास्ति, तथापि यदा वयं विच्छेद इति लिखामः तदा किं भवति? च वर्णस्य आगमनं भवति, तदेव उच्यते आगमः इति। तथैव अन्यमेकम् उदाहरणम् अत्र पश्यन्तु, द्वितीयम् उदाहरणं सं युक्त कृतं, यदा लिखामः किं भवति? संस्कृतं, तत्र स इत्यस्य द्वितीयसकारस्य आगमनमेव आगमः इति उच्यते। अवगच्छन्ति इति चिन्तयामि। अर्थात् यः वर्णः, यः नूतनः वर्णः मध्ये प्रविशति, मध्ये आगत्य तिष्ठति, यथा अत्र सकारस्य आगमनं, यथा चकार च इति वर्णस्य आगमनम्, एते सर्वे किं भवन्ति? आगमः इति उच्यते एव। एतेषाम् अन्यनाम किं भवति? आगमः इति उच्यते एव। अर्थात् कदाचित् प्रश्नं भवितुम् अर्हति, यदा कश्चित् वर्णः बहिष्टात् आगत्य कस्यचित् वर्णस्य समीपे मित्रवत् तिष्ठति तदा किम् उच्यते? आगमः इति उच्यते, अथवा आगमः इति इत्यस्य परिभाषा का इत्यपि प्रश्नः भवितुम् अर्हति एव। पूर्वपरीक्षासु अपि प्रश्नः आसीत्, अतः अत्यन्तमहत्त्वपूर्णं भवति आगम इत्यस्य का परिभाषा भवति। कस्यचित् वर्णः बहिष्टात् आगत्य यदा अन्यवर्णस्य समीपे तिष्ठति तदा सः आगमः इति उच्यते। परवर्ती अस्ति, परवर्तिसमये किं वदति? न उपपदम् इति। उपपदम् इत्युक्ते किम्? एतद् ज्ञातव्यम्। उपपदानि कानिचन उपपदानि एव भवतां पुरस्तात् प्रदर्शयामि, पश्यन्तु। नमः, उभयतः, निकषा, पुरतः, तद्वदेव अन्य एकमस्ति सः, साकं, बहिः, हा एवं वक्तुम् अर्हन्ति। कानिचन उपपदानि भवन्तः वदन्तु, के कानि कानि उपपदानि सन्ति। अहं तु अत्र कानिचन उपस्थापितवान् एव, इतोपि अन्यनामानि उक्तवान्। इदानीम् उपपदस्य परिभाषा का अस्ति पश्यन्तु। उपपदस्य परिभाषा भवति, किमपि सुबन्तपदं यदि कृत् प्रत्ययुक्तधातूना सह युक्तं भवति तदा तद् उपपदम् इति उच्यते। एतत् परिभाषां तस्य स्मरणे स्थापयतु। सुबन्तपदं यदि कृत् प्रत्ययुक्तधातूना सह युक्तं भवति तदा तद् उपपदम् इति उच्यते। यथा नमः शिवाय, अत्र उपपदं किं भवति? शिवाय इति भवति। पश्यतु, नमः इति किं भवति? एकम् उपपदम् अस्ति। उपपदम् इति एकं स्पष्टं भवतु, उप इत्यस्य शब्दस्य अर्थं भवति समीपम्। अर्थात् नमः इति अत्र शब्दमस्ति, क्षणमेकं दर्शयामि, पश्यन्तु। शब्दः किमस्ति? नमः इति। नमः इति शब्दं किं भवति? उपपदं भवति। यदा नमः शब्दः आगच्छति तस्य समीपे कः शब्दः भवति? शिवाय इति शब्दमेव वयं लेखितुं शक्नुमः, अन्यशब्दं न लेखितुं शक्नुमः एव। शिवाय इति शब्दमेव तत्र नमः समीपे भवति। किमर्थं? न चतुर्थी व्यक्ति
नमः योगे चतुर्थी इति निर्धारितम् अस्ति, अतः किं भवति शिवाय शब्द एव तस्य उपपदम् अस्ति अथवा निकटतस्य भवति। तत्वत एव पश्यन्तु उभयतः, उभयतः अस्माकं द्वितीयविभक्ति मध्ये भवति, अतः अत्र किं लिखितुं शक्नुमः ग्रामम् इत्येव अत्र उपपदं भवितुम् अर्हति, अथवा द्वितीयविभक्तियुक्तं पदम् अत्र उपपदम् इति भवितुम् अर्हति। निकषापि तथैव विद्यालयम् इति चिन्तयतु, ग्रामम् इति चिन्तयतु, पुरतः अस्ति यत् पुरतः योगे षष्ठीविभक्ति भवति, अतः विद्यालयस्य अथवा ग्रामस्य इति भवितुम् अर्हति। यतोहि एतत् किं भवति उपपदम् इति अस्माकं भवति ग्रामस्य पुरतः। अनन्तरं पश्यन्तु उपपदम् इति किं ज्ञातवन्तः, उप इति शब्दस्य अर्थं किम् अहम् उक्तवान्, समीपम् इति। एतदपि स्मरणे स्थापयन्तु, कदाचित् प्रश्नः भवितुम् अर्हति। केनापि निकटवर्तिपदेन सह अन्वितम् एव उपपदम् इति उच्यते, अर्थात् निकटवर्तिशब्देन सह यदा सम्पर्कः भवति तदेव उपपदम् इति उच्यते। अहमत्र उदाहरणमाध्यमेन स्पष्टतां कृतवान्, कानिचित् उपपदानि अपि मया उक्तं, यथा द्वितीयव्यक्तिमध्ये उभयतः अस्ति, अभितः भवति, परितः भवति, तद्वदेव निकषा अस्ति, तथैव तृतीयव्यक्ति यदि पश्यामः चेत् सः साकम्, एते सर्वे पदानि अपि किं भवन्ति उपपदानि भवन्त्येव। भवन्तः अपि कमेण्ट् बाक्स् मध्ये पञ्च सप्त उपपदानि अपि लिखन्तु एव। इदानीम् आगमः अभवत्, परवर्तिसमये उपपदम् अपि जातम्, इदानीम् उपधा इति किम् अस्ति पश्यामः एव। अत्यन्तमहत्त्वं भवति एव उपधा इति सन्दर्भात् प्रश्नः अपि विगतेषु समयेषु आसीदेव, किं नाम उपधा इति। अन्तिमवर्णस्य पूर्ववर्ण उपधा इति उच्यते, एतत् स्मरन्तु। उपधा इत्युक्ते किम्? अन्तिमवर्णस्य पूर्ववर्णः उपधा इति उच्यते। यथा उदाहरणम् अत्र उल्लिखितम् अस्ति, गम् इत्यस्मिन् अन्तिमवर्णस्य पूर्ववर्णः उपधा इति भवति। अत्र किमस्ति, गम् इति एकम् उदाहरणं मध्ये वदति, गम् इति एकम् अस्ति, अत्र मातः पूर्ववर्णः कः अस्ति? ग। ग अपि स्वतन्त्रं न भवति, ग मध्ये कः अस्ति? अकारः अस्ति, अतः किं भवति अत्र उपधा अत्र अभवति। तत्र मूलसूत्रं किम् अस्ति? अलो अन्त्यात् पूर्व उपधा। एकवारं पुनश्च अवगच्छन्तु, सूत्रम् अत्र वदति अलो अन्त्यात् पूर्व उपधा, पूर्ववर्णः किं भवति? उपधा भवति। अर्थात् गम् इति अस्ति चेत् अत्र के के वर्णाः सन्ति पश्यन्तु, ग, हलन्त, अ, पुनश्च म। किं वदति? अन्तिमवर्णस्य पूर्ववर्णः कः अस्ति? अकार भवति। एवं प्रकारेण अहमत्र इतोपि एकम् उदाहरणं वदामि, यथा नूतनमेकः शब्दः अस्ति रामः इति चिन्तयतु, राम इत्यत्र किम् उपधा भवति? राम इत्यत्र भवति मक, म एव उपधा भवति, यतोहि अन्तिमवर्णः अत्र किम् अस्ति? राम इति पश्यन्तु, र हलन्त आ, म हलन्त आ, अन्तिमवर्णस्य पूर्ववर्णः, अन्तिमवर्णः अस्ति आ, एतस्य पूर्ववर्णः भवति म, अतः सम्यक् विकल्पः किं भवति? म इति भवति। तद्वदेव इतोपि नूतननाम कस्यचित् वदन्तु, तद् वदन्तु, तस्य कस्यचित् नाम अपि अत्र स्थापयितुं शक्नुमः, रमा इति पश्यन्तु, रमा तु अभवत्, रामवत् एव रमा भवति एव, तत् न चिन्तनीयं। देवी इति चिन्तयन्तु, देवी इति अस्ति, अत्र अन्तिमवर्णः किम् अस्ति? द, परवर्तिसमये ए, ब हलन्त, अनन्तरम् अस्ति इ, अन्तिमवर्णस्य पूर्ववर्णः इत्युक्ते बकारः भवति एव। तथैव सर्वे अपि स्वस्य स्वनाम स्वस्य उपधा स्वनामस्य उपधा किं भवति एकवारं कमेण्ट् बाक्स् मध्ये वदन्तु एव। अनेन ज्ञानं भवति एव कति छात्राः अवगच्छन्ति न अवगच्छन्ति, अतः स्वनामस्य अन्तिमवर्णः यद् भवति अथवा स्वनामस्य उपधा किम् आगच्छति तद् वदन्तु एव। तत्र परवर्तिसमये अस्ति टी इति, टी संज्ञा, उपधा टी, एतयोः मध्ये बहु प्रभेदः नास्ति, सामान्यप्रभेदः अस्ति, अतः बहूनां कन्फ्यूज् अपि भवति। किं वदति टी, टी संज्ञा? शब्दानाम् अन्तिमस्वराणां टी संज्ञा भवति। शब्दः अस्ति रामः इति चिन्तयतु, अत्र अन्तिमस्वरवर्णः किं भवति? टी संज्ञा भवति। शब्दव्यञ्जनान्त भवति चेत् तत्र व्यञ्जनयुक्तस्य अन्तिमस्वरस्य टी संज्ञा भवति। अत्र अतः सूत्रमत्र भवति अचो अन्त्यादि टी इति, एतत् न स्मरणे यदि भवति चेदपि चिन्ता नास्ति। पश्यन्तु किं वदति, शब्दानाम् अन्तिमस्वराणां टी संज्ञा भवति, अर्थात् यदि शब्दः किमस्ति? रामः इति अस्ति, अत्र द्रष्टुं भवन्तः अर्हन्ति, अत्र रामः इति शब्दः अस्ति चेत् अत्र विभाजनं कुर्वन्तु, क्षणमेकं, र हलन्त आ, म हलन्त अ, अत्र किं वदति सः?
अन्तिमस्वरवर्णः इत्युक्ते किम् अस्ति अत्र अकार अस्ति अतः टी संज्ञा कस्य भवति इति वर्णस्य भवति तद्वदेव देवी इति आगच्छति चेत् अत्र टी संज्ञा कस्य भविष्यति इकारस्य एव यतो हि पश्यन्तु द हलन्त ए पुनश्च ब हलन्त प्लस ई स किं वदति अन्तिमस्वरस्य अन्तिमस्वर किम् अस्ति इकार अस्ति कदाचित् प्रश्न आगच्छति मनसि यदि अन्तिमवर्णः व्यञ्जनवर्णः भवति यथा अत्र पश्यन्तु गम् इति अस्ति अत्र किं भविष्यति यतो यत्र तु व्यञ्जनवर्णः अस्ति अन्तिमस्वरः वदति अतः अत्र के वर्णाः सन्ति पश्यन्तु ग हलन्त अ म हलन्त अत्र किं भवति टी संज्ञा अम् अर्थात् अन्तिमस्वरवर्णः अनन्तरं व्यञ्जनवर्णः एतयोः भवति अतः अत्र टी संज्ञा भवति अम् इति राम मध्ये केवलम् अ आसीत् किन्तु अत्र अम् इति भवति तद्वदेव अन्यमेकम् अहम् अत्र वदामि राजन् राजन् मध्ये टी संज्ञा किं भवति भवन्तः कमेण्ट् बाक्स् मध्ये वदन्तु पुनश्च स्वनाम अपि स्वनाम मध्ये अथवा किं तत्र टी संज्ञा आगच्छति तदपि भवन्तः तत्र कमेण्ट् बाक्स् मध्ये वदन्तु एकवारं पुनश्च अत्र पश्यन्तु टी संज्ञा किं वदति न अन्तिम शब्दानाम् अन्तिमस्वराणां टी संज्ञा भवति यदि व्यञ्जनान्तः भवति चेत् व्यञ्जनयुक्तस्य अन्तिमस्वरस्य टी संज्ञा यथा राम मध्ये अकार आगच्छति राजन् मध्ये अन आगच्छति स्वनामस्य किं तत्र टी संज्ञा भवति तदपि भवन्तः सूचयन्तु एव परवर्ती समये अस्ति आदेशः इति पूर्वं दृष्टवन्तः आगमः इत्युक्ते किम् अद्य इदानीं पश्यामः आदेशः इत्युक्ते किम् एकस्य वर्णस्य स्थाने अन्यवर्णस्य आगमनम् एव आदेशः इति उच्यते एकस्य वर्णस्य स्थाने अन्यवर्णस्य आगमनम् एव आदेशः उच्यते यथा पश्यन्तु अत्र उदाहरणम् एकं पश्यन्ति चेत् सम्यक् रूपेण ज्ञानम् आगच्छति यथा धातुः अत्र अस्ति पिबति इति पिबति मध्ये अस्माकं मूलधातुः किम् अस्ति पा इति स्थाने अस्माकम् आगमनं किं भवति पिब इति तर्हि पा स्थाने बकारस्य आगमनं कुतः भवति भो आकारस्य निष्कासनं भवति आकारस्य निष्कासनं कृत्वा इब् इति आगमनं तत्र भवति तदेव किम् उच्यते आदेशः इति उच्यते अर्थात् एकस्य वर्णस्य स्थाने अन्यवर्णस्य आगमनम् यत् वक्तुं शक्नुमः किम् एतत् जबर्दस्ति इति अर्थात् अत्र पश्यन्तु एकवारम् अहम् अत्र प्रदर्शयामि पश्यन्तु पा धातु इति अस्ति किन्तु यदा तदृश्य रूपं चलति तदा किं भवति पिब् इति चलति तर्हि आकारस्य गमनं कुत्र अभवत् आकारस्य गमनं कुत्र अभवत् पुनश्च इव् इति एतस्य आगमनं कुतः भवति एव इव् एव किम् अस्ति अत्र विभाजनं कृत्वा प्रदर्शयामि चेत् ज्ञानं भविष्यति पा इति अस्ति मूलधातु तस्य परिवर्तनं किं भवति पिब् इति रूपं भवति अनन्तरं वयं पिबति पिबतः पिबन्ति इति वदामः एव तर्हि पा मध्ये कः अस्ति प हलन्त आ अस्ति पिब् मध्ये किम् अस्ति प हलन्त इ ब अस्ति तर्हि इब् इति किम् अस्ति अत्र आगमनं भवति एव आ इत्यस्य स्थाने किं भवति इब् इत्यस्य आदेशः एव भवति एतदेव किम् उच्यते आदेशः इति उच्यते उदाहरणम् अत्र उदाहरणमाध्यमेन अत्र अपि सः वदति पिबति इत्यत्र पा धातुः अस्ति किन्तु तत्र आदेशः किं भवति पिब् इति आदेशः भवति पिब् इब् इत्यस्य आगमनं भवति एव तेन किं भवति पा धातुः पिबति इति रूपं चलति लट् लकारे अस्तु परवर्ती अस्ति पश्यन्तु उपसर्गः इति उपसर्गसन्दर्भात् अपि प्रश्नः भवति एव धातुभ्यः पूर्वं प्रयुज्यमानानि प्र पर उप इत्यादीनि अव्ययशब्दखण्डानि उपसर्ग इति उच्यन्ते अर्थात् धातूनां पूर्वम् एतत् स्मरणे स्थापयन्तु उपसर्गाणां प्रयोगः कुत्र भवति सर्वदा धातूनां पूर्वमेव भवति अर्थात् क्रियापदानां पूर्वं न तु शब्दरूपाणां पूर्वं वा किं भवति यानि यानि प्र पर उप इत्यादि अव्ययखण्डानि सन्ति तानेव वयम् उपसर्ग इति वदामः उपसर्गाणां सङ्ख्या अस्ति द्वाविंशति एतदपि स्मरामः एव उपसर्गाणां सङ्ख्या किं का भवति द्वाविंशति भवति केचते प्र पर अप सम् अनु अप् निस् निर् दुस् दुर् बि आङ् नि अधि अपि अति सु उत् अभि प्रति परि उप एवं प्रकारेण एतेषां सङ्ख्या भवति द्वाविंशति इति भवन्तः अपि चिन्ता मा कुर्वन्तु अहम् एतस्य पी डि एफ़् तु वाट्सप् पुनश्च टेलिग्राम् उभयत्र प्रेषयामि एतावत् यदि भवन्तः नूतनाः सन्ति तर्हि तत्र डिस्क्रिप्शन् मध्ये अपि लिङ्क् अस्ति वाट्सप् समूहस्य तत्रैव भवन्तः प्रविष्टुम् अर्हन्ति अग्रे पश्यामः उपसर्गविषये अपि एकं श्लोकमपि प्रसिद्धं भवति कदाचित् तद् श्लोकमपि परीक्षासु अपि आगच्छति उपसर्गेण धात्वार्थ बलात् अन्यत् बलात् अन्य प्रतीयते
प्रहारहार संहार विहार परिहारवत अर्थात उपसर्ग द्वारा धातूनाम अर्थः बलात् अन्यत्र नियते अन्यत्र गच्छति यथा अत्र शब्द किम् अस्ति हार इति एकम् अस्ति चिन्तयतु तत्र प्रउपसर्ग व्यवहारं कुर्मः चेत् प्रहार इति भवति पुनश्च हारः इति आगच्छति संहार इति आगच्छति विहार इति एकम् अर्थं भवति परिहार इति भवति अर्थात् उपसर्गस्य प्रयोग द्वारा प्रत्येकस्य शब्दस्य अर्थम् अपि भिन्नं भिन्नं भवति तथा स वदति उपसर्गेण उपसर्ग द्वारा धातूनाम् अर्थ बलात् अन्यत्र नयति उपसर्गाणां संख्या का अस्ति द्वाविंशति अस्ति एतदपि स्मरणीयम् उपसर्गाणां प्रयोग कुत्र भवति धातूनां पूर्व धातूनां पूर्वमेव व्यवहारं भवति अस्तु अग्रे पश्यामः अग्रे किं वदति कृत् प्रत्ययः वदति स कृत् इति कृत् इत्युक्ते किं वदति न धातूनाम् अन्ते प्रयुज्यमानः प्रत्ययः कृत् प्रत्ययः उपसर्गाः धातूनां पूर्वं व्यवहारं भवति किन्तु कृत् प्रत्ययः धातूनाम् अन्ते व्यवहारः भवति किन्तु तत्रापि स वदति तिप्तस्जि एते तिङ् प्रत्ययः न भविष्यन्ति तिप्तस्जि आदि तिङ् प्रत्ययः न भविष्यन्ति एतान् त्यक्त्वा एतान् परित्यज्य अन्य ये प्रत्ययाः सन्ति ते प्रत्ययाः एव किम् उच्यन्ते कृत् प्रत्ययः इति उच्यन्ते धातूनाम् अन्ते प्रयुज्यमानः प्रत्ययः भवन्तः अपि एकमेकं तत्र उदाहरणमपि लिखन्तु अनेन ज्ञानं भवति कियत् भवन्तः अवगतवन्तः इति धातूनाम् अन्ते उदाहरणम् एकं पश्यन्तु पठयुक्त ल्यूट् पठनम् इति भवति तद्वदेव पठ इति अत्र धातुः अस्ति धातुः परं किमस्ति कृत् प्रत्ययः अस्ति ल्यूट् इति पठ प्लस् ल्यूट् पठनम् इति सिद्धं भवति तद्वदेव किं वदति कृ प्लस् त्वा कृत्वा अत्र त्वा प्रत्ययः अस्ति कृत् प्रत्ययः किमस्ति त्वा प्रत्ययः अस्ति तथैव किं भवति भवन्तः वदन्तु गम् प्लस् ल्यूट् किं भवति पुनश्च पठयुक्त त्वा किं भवति एतदपि वदन्तु पठयुक्त त्वा किं भवति इतोपि अत्र कमेंट बॉक्स मध्ये अपि इतोपि वदन्तु एकं तीन प्रत्ययं व्यवहारं कृत्वा एकं शब्दं वदन्तु अपि लिखन्तु अनेन ज्ञानं भवति कः नाम कियत् स अवगतवान् इति अस्तु ज्ञातवन्तः एव कृत् प्रत्ययः के धातूनाम् अन्ते एषां प्रत्ययानां व्यवहारः भवति तदेव कृत् प्रत्ययः इति उच्यते एव यथा त्वा तुमुन् तीन् एते सर्वे प्रत्ययाः आगच्छन्ति ल्याप् परवर्तिसमये वदति किं कृत्य क्षणम् एकं हा कृत्य कृत्यमध्ये किं वदति तव्य अनियर् यत् णियत् क्यप् एते प्रत्ययाः कृत्यप्रत्ययस्य अन्तर्भुक्ता भवन्ति यथा तव्य इति पदं व्यवहारं कृत्वा गम् युक्त तव्य इति व्यवहारं कुर्मः चेत् तत्र किम् आगच्छति गन्तव्यः इति भवति तव्य इत्युक्ते पश्यन्तु गम् युक्त तव्य कुर्मः चेत् गन्तव्यः अन्यर् प्रत्यय व्यवहारं कुर्मः चेत् गमनीयः तद्वदेव अन्येषामपि भवति एव अतः वदति तव्य प्रत्ययः अन्यर् प्रत्ययः यत् णियत् क्यप् इमे प्रत्ययाः कृत्यप्रत्ययस्य अन्तर्भुक्ता भवन्ति एतत् सर्वं भवन्तः स्मरणे स्थापयन्तु परवर्तिसमये वदति गुणः किं गुणः ए औ अर् च एते गुणः इति नामधेयं किम् अस्ति भवन्तः यदि सन्धि इति विषयं पठितवन्तः तत्र भवन्तः एतत् अनुभूतवन्तः इति चिन्तयामि ए इति वर्णः किं भवति पश्यन्तु एकारस्य आगमनं भवति अणमेकम् अत्र हा लेखनी न चलति हा अनद्वयम् अभवत् एव क्षणमेकं हा अ पुनश्च इ एतयोः मेलनेन कस्य आगमनं भवति एकारस्य एव क्षणमेकम् एकारस्य आगमनम् एव भवति अर्थात् अ प्लस् इ एतयोः योजनेन एव एकारस्य आगमनं भवति तद्वदेव उकारस्य आगमनं कथं भवति उकारस्य आगमनं निमित्तं क्षम्यताम् ओकारस्य अ प्लस् उ एतयोः मेलनेन ओकारस्य आगमनं भवति तद्वदेव किं भवति अर् इति वर्ण कथं भवति अर् इति अर् इति वर्णस्य आगमनम् अ प्लस् रु एतयो योजना द्वारा किं भवति अर् इति वर्णस्य एव आगमनं भवति अतः वक्तुं शक्नुमः ए औ अर् एतेषां किम् अस्ति गुणः एव भवति केन गुणः भवति न अप् युक्त इकारद्वारा इकारस्य भवति उकारद्वारा उकारस्य रुकारद्वारा कस्य भवति अर् इत्यस्य एव गुणः भवति
अतः एतत् स्मरणे स्थापनीयम्। गुणः के इति कदाचित् प्रश्नः भवितुम् अर्हति एव, अथवा इकारस्य गुणः केन सह मिलित्वा भवति, अथवा इकारवर्णस्य आगमनं कथं भवति, एतादृशप्रश्नः कदाचित् भवितुम् अर्हति एव। अत्र विस्पष्टं कृतवान् सः, अ प्लस् इ इत्युक्ते ए, अ प्लस् उ इक्वल् टु औ, अ प्लस् रु इक्वल् टु अर्, एतेषां गुणं भवति एव। परवर्ती समये वदति तद्धीतम्। तद्धीतम् इति शब्दस्य अर्थम् इदानीं वयं जानीमः किं भवति। तद्धीतम् अर्थात् संज्ञा सर्वनाम इत्यादीनाम् अन्ते प्रयुज्यमानः प्रत्ययः तद्धितप्रत्ययः इति उच्यते। अर्थात् सर्वनाम संज्ञा अस्ति, सर्वनाम अस्ति, एतेषाम् अन्ते ये प्रत्ययाः व्यवहारः भवन्ति ते एव प्रत्ययः किम् इति उच्यन्ते, तद्धितप्रत्ययान्ते इति उच्यन्ते। यथा अणप्रत्ययः सिव् प्लस् अण सैवः, एतत् किं भवति, अस्माकं सिद्धं भवति एव। अवगच्छन्ति इति चिन्तयामि, तद्धितविषये तु ज्ञातवन्तः इति चिन्तयामि। तु अद्य एतावदेव चर्चां कुर्मः। यत् चर्चां कृतवन्तः एकवारं पुनश्च तेषां सिंहावलोकनं कुर्मः, अनन्तरं पुनश्च आगामिसत्रे नूतनं ये परिभाषिकशब्दाः सन्ति तान् आलोचयामः एव। एकवारं पश्यन्तु किं वदति सः, आगमः अर्थात् कस्यचित् वर्णस्य स्थाने बहिष्टात् आगत्य यदि कश्चन वर्णः भवति तर्हि तदेव उच्यते किम् अस्माकम् आगमः इति। उपपदम्, उपपदानां विषये उक्तवान्, उपपदम् अर्थात् पदस्य निकटे यः वर्णः भवति तदेव उपपदम् इति उच्यते। केचन उपपदः यथा नमः, उभयतः, निकषा, पुरतः, पृष्ठतः, परितः, एते सर्वे उपपदानि अस्माकं भवन्ति एव। अग्रिमे किमस्ति उपधा। उपधा किं वदति, अन्तिमवर्णस्य पूर्ववर्ण एव उपधा इति उच्यते। अन्तिमवर्णस्य पूर्ववर्ण अर्थात् पी इति अस्ति चेत् तत्र अन्तिमवर्णस्य पूर्ववर्ण किम् अस्ति, इ इति भवति, तदेव रामस्य किं भवति, म इति भवति। परवर्ती समये अस्ति टी संज्ञा, अचो अन्त्यादि टि, अर्थात् अत्र किं वदति, शब्दानाम् अन्तिमस्वराणाम् एव टी संज्ञा भवति। यथा रामस्य किम् अस्ति, अ इति टी संज्ञा भवति, राजन् इत्यत्र अन इति टी संज्ञा भवति। परवर्ती समये अस्ति आदेशः, एकस्य वर्णस्य स्थाने अन्यवर्णस्य एव आगमनमेव आदेशः इति उच्यते। एकस्य वर्णस्य स्थाने अन्यवर्णस्य आगमनम् आदेशः इति भवति। परवर्ती समये अस्ति उपसर्गः, द्वाविंशति उपसर्गाः सन्ति, एतत् स्मरणे स्थापनीयं। धातूनां पृष्ठतः पुरतः एव उपसर्गाणां प्रयोगः भवति। परवर्ती समये अस्ति कृत् प्रत्ययः, कृत् प्रत्ययः इत्युक्ते धातूनाम् अन्ते प्रयुज्यमानः प्रत्ययः कृत् प्रत्ययः इति उच्यन्ते एव। किं तत्र तिप्तस्य एते प्रत्ययः न व्यवहारं भवन्ति, यथा ल्युट् प्रत्ययः, त्वा प्रत्ययः, तीन् प्रत्ययः, घञ् प्रत्ययः। परवर्ती समये वदति कृत्यप्रत्ययः, किं वदति अत्र, न तव्य, अन्य, रिय, तण्य, तिक्य, एते प्रत्ययाः किं भवन्ति अस्माकं कृत्यप्रत्ययः भवन्ति। परवर्ती समये वदति गुणः, ए, औ, अर्, एतेषामेव गुणः भवति, ए वर्णस्य उच्च आगमनं भवति ए अ प्लस् इ, औ वर्णस्य आगमनं भवति अ प्लस् उ, रु इति अर् इति वर्णस्य आगमनं भवति अ प्लस् रु, एवं प्रकारेण एतेषां वर्णानां गुणः भवति। परवर्ती समये वदति तद्धितम् इति, तद्धितम् अर्थात् सर्वनाम अथवा संज्ञा इत्यादीनाम् अन्ते प्रयुज्यमानः प्रत्ययः एव तद्धितप्रत्ययः इति उच्यन्ते एव। तद्धित इत्युक्ते शब्दानाम् अन्ते, संज्ञा सर्वनाम इत्यादीनाम् अन्ते प्रयुज्यमानः किं प्रत्ययः एव तद्धितप्रत्ययः इति उच्यन्ते एव। मित्राणि, एतदेव अद्यतनसत्रमासीत् यत्र वयं नाम परिभाषिक नाम प्रकरणस्य कांश्चन मुख्यबिन्दून् वयम् आलोचितवन्तः। पुनश्च अग्रिमसत्रे इतोपि अधिकम् आलोचनां कुर्मः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, शुभरात्रि, पुनः मिलामः आगामिसत्रे।